मम सर्वरक्षां न्यस्त्याङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मास्सिग्धेषु चाप आशां दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशा स्थलेषु माया वटुवामनो व्यात्तिविक्रमः खेवतु विश्वरूपः। दुर्गेषु टव्याजिमुखादिषु प्रभु पायान् सिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनिर्दुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदृष्टयोन्नीतधरो वराः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मात् खिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्त्वस्तयोगा दथयोगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा द्वयशीर्षा मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशिवो निर्जितात्मा यज्ञश्च लोका दवताञ्जनान्तात् बलो गणात्क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्या गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राणोदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवो परान्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे हृषीकेश उत्तार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्रीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तम् दन्दग्धिदन्धग्धरिसैन्यमाशु कक्षं यथावात् सखो हुताशः। गदे शनिस्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रयासी। कूष्माण्डमैनायक रक्ष रक्ष भूतग्रहांश्चूर्णय चूर्णयारीन्। त्वं यातुधान प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टि। दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्दि छिन्दि। चक्षुंषि चर्मच्छतचन्द्रछादय द्विषां घोनां हर पापुचक्षुषाम्। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दृष्टिभ्यो भूतेभ्यो होम्य एव वा। सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषपृच्छेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरिर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षुर्ध्व मदः समन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः।